जानकीकान्तस्मरणं जय जय राम राम। श्री सीता लक्ष्मण भरत शत्रुघ्न हनुमत् समेत श्रीरामचंद्र परब्रह्मणे नमः। सर्गः 13 श्लोक नंबर 46। यदि तु प्रतिगच्छामि सीतामनधिगम्यताम् अंगदः सहितः सर्वैर्वानरैर्न भविष्यति। विनाशे बहवो दोषा जीवन् प्राप्नोति भद्रकम्। तस्मात् प्राणान् धरिष्यामि ध्रुवो जीवति सङ्गमः। एवं बहुविधं दुःखं मनसा धारयन् बहु नाध्यगच्छत् तदा पारं शोकस्य कपिकुञ्जरः। ततो विक्रममासाद्य धैर्यवान् कपिकुञ्जरः रावणं वा वधिष्यामि दशग्रीवं महाबलम्। काममस्तु हृता सीता प्रत्याचीर्णं भविष्यति। अथवैनं समुत्क्षिप्य उपर्युपरि सागरम् रामायोपहरिष्यामि पशुं पशुपतेरिव। इति चिन्ता समापन्नः सीतामनधिगम्यताम् ध्यानशोकपरीतात्मा चिन्तयामास वानरः। यावत् सीतां न पश्यामि रामपत्नीं यशस्विनीं तावदेतां पुरीं लङ्कां विचिनोमि पुनः पुनः। सम्पाति वचनाच्चापि रामं यद्यानयाम्यहम् अपश्यन् राघवो भार्यां निर्दहेत् सर्ववानरान्। इहैव नियताहारो वत्स्यामि नियतेन्द्रियः। न मत्कृते विनश्येयुः सर्वे ते नरवानराः। अशोकवनिका चापि महतीयं महाद्रुमा इमामधिगमिष्यामि न हीयं विचिता मया। वसून् रुद्रांस्तथादित्यानश्विनौ मरुतोऽपि च नमस्कृत्वा गमिष्यामि रक्षसां शोकवर्धनः। जित्वा तु राक्षसान् देवीमिक्ष्वाकुकुलनन्दिनीं सम्प्रदास्यामि रामाय सिद्धिमिव तपस्विने। समुहूर्तमिव ध्यात्वा चिन्ता विग्रथितेन्द्रियः उदतिष्ठन्महाबाहुर्हनूमान् मारुतात्मजः। नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोऽस्तु चन्द्राग्निमरुद्गणेभ्यः। सतेभ्यस्तु नमस्कृत्वा सुग्रीवाय च मारुतिः दिशः सर्वाः समालोक्य सोऽशोकवनिकां प्रति। स गत्वा मनसा पूर्वमशोकवनिकां शुभाम् उत्तरं चिन्तयामास वानरो मारुतात्मजः। ध्रुवं तु रक्षो बहुला भविष्यति वनाकुला अशोकवनिका पुण्या सर्वसंस्कारसंस्कृता। रक्षिणश्चात्र विहिता नूनं रक्षन्ति पादपान्। भगवानपि विश्वात्मा नातिक्षोभं प्रवायति। संक्षिप्तोऽयं मयात्मा च रामार्थे रावणस्य च। सिद्धिं दिशन्तु मे सर्वे देवाः सर्षिगणास्पृह। ब्रह्मा स्वयं भूर्भगवान् देवाश्चैव तपस्विनः
सिद्धिमग्निश्च वायुश्च पुरुहूतश्च वज्रभृत् वरुणः पाशहतश्च सोमादित्यो तथैव च अश्विनौ च महात्मानौ मरुतः सर्व एव च सिद्धिं सर्वाणि भूतानि भूतानां चैव यः प्रभुः दास्यन्ति मम ये चान्येऽप्यदृष्टाः पथिगोचराः तदुन्नसं पाण्डुरदन्तमव्रणं शुचिस्मितं पद्मपलाशलोचनं द्रक्ष्ये तदार्यावदनं कदान्वहम् प्रसन्नताराधिपतुल्यवर्चसम् क्षुद्रेण हीनेन नृशंसमूर्तिना सुदारुणालङ्कृतवेषधारिणा बलाभिभूता ह्यबला तपस्विनी कथं नु मे दृष्टिपथेद्य सा भवेत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 13 सर्गः। जानकीकान्तस्मरणं जय जय राम राम।